वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्री प्रत्यय प्रकरण अव्ययभाव प्रकरणं समाश्रित्य यत् दशमं पत्रं प्रवर्तते। अत्र स्त्री प्रत्यय प्रकरणे प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रार्थः विचार्यते। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रस्य लघुव्याख्यानम्, अस्मिन् सूत्रे पदकृत्यविचारः, एवं कात् इत्यत्र क इति वर्णग्रहणमेव न तु समुदायस्य ग्रहणम् इत्यत्र ज्ञापकत्वं, लघुशब्देन्दुशेखररीत्या सूत्रस्य उदाहरण प्रत्युदाहरण विचारः, अन्ते पाठस्य सारः इत्येते अंशाः अद्यतने पाठे प्राधान्यं वहन्ति विचारयितुम्। अतीते पाठे डाबुभाभ्याम् अन्यतरस्याम् अन उपधालोपिनो अन्यतरस्याम् इति सूत्रद्वये विचारः कृतः। आद्ये सूत्रे नाम डाबुभाभ्याम् अन्यतरस्याम् इति सूत्रे उभाभ्याम् इति विशेषणस्य सार्थक्यं तथा अन्यतरस्याम् ग्रहणस्य सार्थक्यं च प्रदर्शितम्। तत्र अन्यतरस्याम् ग्रहण विषये वार्तिककाराणां भाष्यकाराणां च आशयभेदोऽपि विचारितः। तत्र शेखररीत्या सूत्रार्थविचारः सम्पन्नः। तदनन्तरम् अन उपधालोपिनो अन्यतरस्याम् इति सूत्रार्थः विचारितः। तत्र अन्यतरस्यां ग्रहणस्य सार्थक्यं विचारितम्, अन्ते पाठस्य सारः इत्येवमाद्याः अंशाः अतीते पाठे विस्तरेण निरूपिताः। अत्र आदौ अद्यतनपाठस्य उपोद्घातरूपेण किञ्चित् प्रस्तूयते। प्रत्ययस्थात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रस्य लघुव्याख्यानं, वार्तिकद्वयविचारः अत्र करिष्यते। एवं सूत्रे क इति शब्देन वर्णमात्रस्य ग्रहणं वा नो चेत् समुदायस्य ग्रहणं वा इति विचारः। एतिका इत्यत्र इत्व अनापत्ति शङ्का, तस्याः शङ्कायाः वारणम्। एवं असुपः इति नाम सूत्रे असुपः इति न अङ्गविशेषणम् इति निरूपणं। ततः शेखररीत्या अस्य सूत्रस्य उदाहरणानां प्रत्युदाहरणानां च विषये प्रक्रिया विचारः, मामक नरकयोरुपसंख्यानम् इति वार्तिकस्य व्याख्यानम्, अन्ते पाठस्य सारः इत्येवमाद्याः अंशाः परिशील्यन्ते। प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रस्य आदौ लघुव्याख्यानं क्रियते। अष्टाध्याय्यां सप्तमाध्यायस्य तृतीये पादे चतुश्चत्वारिंशत्तमम् इदं सूत्रं प्रत्ययस्थात् कात् पूर्वस्य इति इदाप्यसुपः इति। प्रत्ययस्थात् कात् पूर्वस्य इत् आपि असुपः इत्येवं रीत्या पदविभागः अत्र वर्तते। प्रत्यये तिष्ठति इति प्रत्ययस्थः, तस्मात् प्रत्ययस्थात् सुपिस्थः इति सूत्रेण तत्र स्थाधातोः नाम प्रत्यय इत्युपपदपूर्वक स्थाधातोः क प्रत्ययः भवति प्रत्ययस्थः। एवम् आपि इति पदं वर्तते। प्रत्ययस्थात् कात् पूर्वस्यात् इत् आपि इति सप्तम्यन्तं पदमिदं। तेन तस्मिन्निति निर्दिष्टे पूर्वस्वैति सूत्रानुसारेण आपि परे पूर्वस्य ककारात् पूर्वस्य इत्यर्थः लभ्यते। एवम् असुपः इत्यत्र न सुपु असुपु ततः असुपः इति। तथा च
प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारादेशः स्यात् आपि परे सः आप सुपः परो न चेत् इति सूत्रार्थः सिद्ध्यति। पुनरपि श्रूयताम्। प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारादेशः स्यात् आपि परे सः आप सुपः परो न चेत् इति। उदाहरणं सर्विका कारिका। सर्व इति प्रातिपदिकम्। अस्य प्रातिपदिकस्य अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इति सूत्रेण अकच् प्रत्ययः विधीयते स्वार्थे। अयम् अकच् प्रत्ययः टेः प्राक् भवति इति सूत्रकारैः उक्तम्। नाम सर्व इत्यत्र अचोन्त्यादिटि इति सूत्रानुसारेण टि भवति वकारोत्तरवर्ती अकारः। नाम अकारात् प्राक् अयम् अकच् प्रत्ययः भवति। नाम सर्वु अक सर्वक अधोगणे पररूपे सर्वक इति वर्तते। ततः अजाद्यतष्टाप् इति सूत्रेण अदन्ततामाश्रित्य टाप् प्रत्ययः भवति सर्वक आ। इदानीं प्रक्रियां पश्यामः। आप परः अस्ति। एवम् आपि परे ककारः वर्तते सर्वक इत्यत्र। ककारात् पूर्वम् अकारः अस्ति। तस्य अकारस्य इकारादेशे कृते सर्विका इति भवति। एवमेव कारिका डुकुरी करणी इति धातुः। तत्र डु इत्यस्य ञ् इत्यस्य च इत्संज्ञायबन्धलोपे च कृ। तस्मात् धातोः नुल् तृचौ इति सूत्रेण नुविल् प्रत्ययः कृ व। अचोङ्गि सूत्रेण ऋकारस्य वृद्धि आकारः रपरो भवति। कार् वो इति स्थिति योवर्णागो सूत्रेण वो स्थाने अकादेशे कारक। विशिष्टात् स्त्रीत्वयोक्षायां टाप् प्रत्यये कृते टाप् परः अस्ति इति हेतोः आपि परे कारक इत्यत्र प्रत्ययसम्बन्धी अयं ककारः। कुतः? नुवुल् इत्यत्र यः वो स्थाने आगते इति हेतोः स्थानवद्भावेन अत्र अयमपि प्रत्ययावयो भवति। तत्र ककारात् पूर्वस्य अकारस्य इकारादेशे कृते कारिका इति रूपं भवति इति अस्य सूत्रस्य इदमुदाहरणद्वयं वक्तुं शक्यते। इदानीम् अस्मिन् सूत्रे यानि यानि पदानि नाम विशेषणानि यानि सन्ति तेषां विशेषणानां सार्थक्यविचारः क्रियते। पदकृत्यविचारः इति। सूत्रे अतः इत्युक्त्या नौका इत्यत्र औकारस्य इकारादेशः न भवति। कथम् इत्युक्ते अल्पा नौः इत्यस्मिन् अर्थे नौ इति औकारान्तात् प्रातिपदिकात् अल्पे इति सूत्रेण कप्रत्ययः विधीयते। नौ क अजाद्यतष्टाप् नाम नौक अ। इदानीम् आप् प्रत्ययः परः अस्ति। आपि परे नौका इत्यत्र एवं प्रत्ययसम्बन्धी ककारोऽप्यस्ति किन्तु ककारात् पूर्वम् औकारः अस्ति। अतः यदि अस्मिन् सूत्रे अतः इति नोच्यते चेदम प्रत्ययस्थात् कात् पूर्वस्य अतः नाम अतः इति पदं नोच्यते चेत् नौक इत्यत्र यः औकारः वर्तते तस्यापि औकारस्य स्थाने इत्वं स्यात्। तद्वारणार्थं सूत्रे अतः इत्युक्तम्। अनन्तरं प्रत्ययस्थात् इति वर्तते। तेन धातुस्थः यः ककारः तत्र तु नास्ति। यथा इत्वं न प्रवर्तते। शका इति रूपं नाम शक्ल सामर्थ्ये शक्ल शक्तौ इति वा धातुः। अतः नन्दिग्रहे पचादिभ्यो लिण्यचः इति सूत्रेण अच् प्रत्ययः भवति। शक् अ शक। इदानीम् अच् प्रत्ययः इत्युक्ते कृत् प्रत्ययः। तेन कृत् तद्धित समासाश्च इति सूत्रेण कृदन्तत्वात् शक इत्यस्य प्रातिसंज्ञा। प्रातिसंज्ञायाम् अदन्तत्वम् आश्रित्य अजाद्यतष्टाप् शक आ। आप् परः अस्ति। आप् इत्यस्मात् पूर्वं ककारः अस्ति। ककारात् पूर्वम् अकारोऽप्यस्ति। किन्तु अयं ककारः न प्रत्ययस्थः किन्तु धातुस्थः शक्ल
धातु ककारः वर्तते, अयं ककारः प्रत्ययस्थः नास्ति, प्रत्ययसम्बन्धी नास्ति इति हेतोः अत्र इत्थं न भवति, शका इत्येव भवति इति। एवम् असुपः इत्युक्तम्। प्रत्ययस्तात् कात् पूर्वसिदाप्य असुपः नाम सुपः परो न चेत् इति। नाम यः टाप् सः सुपः परो न चेदेव इति। उदाहरणार्थं बहुपरिव्राजका, बहवः परिव्राजकाः यस्यां नगर्याम् इत्यर्थे बहु जस् परिव्राजक जस् इत्यवस्थायाम् अनेकम् अन्यपदार्थे इति सूत्रेण बहुव्रीहि समासः कृत्तद्धितसमासाश्च इति सूत्रेण समासस्य प्रातिसंज्ञा तेन सुपो धातु प्रातिपदिकयोः इति प्रातिपदिकावयस्य सुपः लुक् भवति, बहुपरिव्राजक अस्मात् टाप् प्रत्ययः क्रियते। इदानीं बहुपरिव्राजक टाप् परः अस्ति, एवं ककारः वर्तते। ककारः कीदृशः इत्युक्ते वस्तुतः परि इत्युपसर्गपूर्वक दर्जगत इत्यस्मात् धातोः नुल् सूत्रेण नुल् प्रत्यये सति अकादेशे सति अदुबधाय सूत्रेण व्रज इत्यत्र अकारस्य बुधाभूतस्य अकारस्य वृद्धौ कृतायां व्राज अक व्राजक। एतावता अत्र टाप् परः अस्ति, एवं ककारः अस्ति, अयं ककारः प्रत्ययसम्बन्धी च अस्ति, ककारात् पूर्वम् अकारोऽप्यस्ति, किन्तु अयं कीदृशः वर्तते इत्युक्ते सुपः परः। कुतः? बहु जस् परिव्राजक जस् इत्युक्ते अयं परिव्राजक इत्यत्र ककारः कीदृशः इत्युक्ते यः पूर्वं सुपो धातु प्रातिसूत्रेण सुपः लुक् जातः जस् इत्यस्य तस्य प्रत्ययलोपे प्रत्ययलक्षणसूत्रेण प्रत्ययलक्षणे कृते सति सुब् वर्तते। एतावता अयं ककारः सुपः पर एव भवति इति हेतोः असुपः तत्र निषेधात् इत्थं न भवति, बहुपरिव्राजका नगरी इत्येव भवति। परिव्राजकशब्दस्य प्रसङ्गात् अर्थं किञ्चित् विचारयामः। परित्यज्य सर्वं व्रजति इति परिव्राजकः, नाम सर्वं परित्यज्य यः व्रजति गच्छति सः परिव्राजकः इति। अत्र प्रसङ्गात् रामायणस्थः श्लोकः उदाह्रियते। सपरिव्राजकच्छद्मा महाकायशिरोधरः प्रतिपेदे स्वकं रूपं रावणो राक्षसाधिपः इति। अत्र परिव्राजक शब्दः स्वीकृतः। सपरिव्राजकच्छद्मा नाम परिव्राजक माया परिव्राजक वेशधारी इत्यर्थः। महाकायशिरोधरः इति। तत्र महाकायः वर्तते, महान्ति शरांसि सन्ति, सः स्वकं रूपं सः राक्षसाधिपः रावणः स्वकं रूपं प्रतिपेदे इति। तत्र सपरिव्राजकच्छद्मा महाकायशिरोधरः प्रतिपेदे स्वकं रूपं रावणो राक्षसाधिपः इत्यत्र परिव्राजकशब्दः उक्तः। एवं सूत्रे कात् इत्युक्तं, नाम प्रत्ययस्तात् कात् पूर्वस्य इति। तेन नन्दना इत्यत्र अनेन सूत्रेण इत्थं न भवति। कथं? टु नदी समृद्धौ इति धातुः। टु आदृङ्गिटोडवः इति संज्ञा, नदी इत्यत्र इकारस्य उपदेशे अजनसूत्रेण संज्ञा तस्वरूपे लोपः। अयं धातुः इदित् भवति इति हेतोः इदितो नुम् धातुः इति सूत्रेण अनुमागमे कृते सति नन्द नन्दिग्रहे पचादिभ्यो ल्युनिन्यचः इति सूत्रेण ल्यु प्रत्ययः। लकारसर्मन्दलोपे योरणागव सूत्रेण यु स्थाने अनादेश कृते नन्द अननन्दन स्त्रीत्वविवक्षायां टाप् प्रत्ययः क्रियते। अत्र टाप् परः अस्ति, प्रत्ययात् पूर्वं नकारः वर्तते। प्रत्ययस्थात् अयं प्रत्ययः एव, एवं न इति प्रत्ययः प्रत्ययमयः, ततः पूर्वम् अकारोऽप्यस्ति, किन्तु अस्मिन् प्रत्यये ककारः नास्ति इति हेतोः नकारः वर्तते। इति हेतोः अस्य सूत्रस्य अप्रवृत्त्या इत्थं तत्र न भवति, नन्दना इत्येव भवति। एवं पूर्वस्य किं परस्य माभूत् कटुका इति उदाहरणं कौमुद्याम्। अत्र कटु इति शब्दः नाम कटुरसवती इति। तत्र कटुशब्दात् पूर्वोक्तया रीत्या अल्पयित्वा किं तत्र क इति प्रत्ययः क्रियते। कटुक
टा प्रत्ययः टा प्रत्ययः अत्र अज्ञाते इति सूत्रेण येन सूत्रेण कटुक आ टा प्रत्ययः परः अस्ति एवं पूर्वं ककारः अस्ति पूर्वस्य इत्युक्तं तेन परः यः वर्तते परस्य ककारस्य मा भूत् इति नाम कटुक इत्यत्र आद्योऽपि ककारः वर्तते तद्रीत्या तत्र न भवति इत्यर्थः तदेव पूर्वमुक्तं कटुक इत्यत्र कटु इत्यस्मात् अज्ञाते नाम अज्ञातः कटुः कटुक टा प्रत्यये परे कटुक आ पूर्वस्य इत्युक्त परस्य इकारः एवं प्रत्ययस्थात् कात् पूर्वस्य अतः इति तवर्करणं कृतं तवर्करणेन किं भवति इत्युक्ते ह्रस्वः अकारः यत्र वर्तते तस्यैव स्थाने इत्थं भवति अनेन सूत्रेण यत्र दीर्घः आकारः वर्तते तत्र न भवति कथम् इति चेत् राका इति वर्तते अत्र दीर्घस्य आकारस्य स्थाने इत्थं न भवति राका कथं रा दाने राति रातः रान्ति ददाति इत्यर्थः अस्मात् धातोः ऋ दा धा रा चिकलिभ्यः कः इति उणादि सूत्रं तेन सूत्रेण क प्रत्यये कृते रा क कृदन्तत्वात् प्रातिसंज्ञा तेन स्त्रीत्वविवक्षायां टा प्रत्यये कृते रा क आ अत्र टा परः अस्ति एवं राक इत्यत्र प्रत्ययसम्बन्धी ककारः अस्ति ककारपूर्वम् अकारोऽपि अस्ति किन्तु अयम् अकारः दीर्घः वर्तते ह्रस्वः नास्ति इति हेतोः अत्र आकारस्य दीर्घस्य स्थाने इत्थं न भवति इति इदानीं प्रश्नः भोः का प्रत्ययः उक्तः किल अत्र ककारस्य लशक्वदध्यति इति सूत्रे निसंज्ञा कुतो नास्ति इति यथा उदाहरणार्थं गोपः इति वर्तते गोदः इति वर्तते गां ददाति अत्र किं भवति आतोरमुसर्गे कः इति सूत्रेण क इति प्रत्ययः क्रियते यदा कप्रत्ययः क्रियते झटिति लशक्वदध्यति सूत्रेण निसंज्ञा एवं कित्वनिमित्तकं कार्यं तत्र प्रवर्तते इति एतावता यदा अयं कप्रत्ययः वर्तते लशक्वतद्धिति सूत्रे निसंज्ञा कुतो नास्ति इति चेत् सत्यम् उणादयो बहुळम् इति सूत्रे बहुळग्रहणात् अत्र ककारस्य इत्संज्ञा प्राप्तापि न प्रवर्तते अतः बहुळग्रहणात् अत्र इकाराद् तत्र ककारस्य इत्संज्ञा नास्ति अत एव राका इत्यत्र यदा का इति प्रत्ययः वर्तते केणः इति सूत्रेण रा इत्यत्र आकारस्य ह्रस्वः भवेत् किन्तु बहुळग्रहणात् केण इति सूत्रेण ह्रस्वोऽपि न प्रवर्तते एवम् आपि परे इत्युक्तं नाम टा प्रत्ययः यदा परः भवति तदानीम् इत्थं भवति तेन कारकः इत्यत्र इदं सूत्रं न प्रवर्तते पूर्वं प्रक्रिया उक्ता अत्र कारक इति शब्दः नाम डुकरीकरणे इति धातुः णुलृसूत्रेण णुल् प्रत्ययः नकारलकरणमन्धलोपि ऊस्थानयोरणगो सूत्रेण अकादेशे सति अचुगणसूत्रेण वृद्धौ रपरत्वे च कार अकारक तदनन्तरं सुप्रत्ययः परः वर्तते पुंस्त्वविवक्षा यदा भवति सुप्रत्ययः परः वर्तते आप परः नास्ति इति हेतोः अन्य सर्वं निमित्तम् अत्र वर्तते का वर्तते अयङ्गकारः प्रत्ययस्थः ततः पूर्वम् अकारः वर्तते सुपः परः नास्ति सर्वाणि निमित्तानि सन्ति किन्तु आप परः नास्ति इति हेतोः अत्र इत्थं न प्रवर्तते अनया रीत्या अस्मिन् सूत्रे यावन्ति विशेषणानि सन्ति प्रत्ययस्थात् कात् पूर्वस्य आपु असुपः इत्यां रीत्या सर्वत्रापि विशेषणानां सार्थक्यं प्रदर्शितम् एवं स्थिते एतावता सूत्रस्य लघुव्याख्यानं सम्पन्नं प्रत्ययस्थात् कात् पूर्वस्य दाप्यसुप इति सूत्रस्य लघुव्याख्यानं सम्पन्नम् अत्र एकं वार्तिकं पठितं यथा मामकनरकयोरुपसङ्ख्यानम् इति नाम वार्तिकस्य प्रवृत्तिः कदा भवति इत्युक्ते उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा मनीषिणः इति नाम प्रत्ययस्था प्रकृते प्रत्ययस्थादिसूत्रणिदित्वम् उक्तं तत् क्वचित् न प्राप्तम् उपसङ्ख्यानं वार्तिकं कृतं यथा वार्तिकं मामक नरकयोः उपसङ्ख्यानं न मामक इति शब्दे नरक इति शब्दे च इत्वस्य उपसङ्ख्यानं कर्तव्यम् इति कथम् इत्युक्ते मम इयं
इत्यर्थे अस्मद् शब्दात् युष्मदस्मदोरन्यतरस्यां कैंच इति सूत्रेण चात् अण् प्रत्ययः क्रियते। नाम अस्मद् अण् इति स्थिते नकारसर्वमन्दलोपः तवकमवकावेकवचने इति सूत्रम्। तेन सूत्रेण अस्मद् इत्यस्य शब्दस्य स्थाने ममक आदेशः ममक अण् इति वर्तते। तेन तद्धिते श्वचामादि सूत्रेण आदिऊर्ध्वौ मामक टाप् प्रत्ययः क्रियते। मामक टाप् अत्रापि इत्थमिष्टं मामिका इति रूपमिष्टं किन्तु सूत्रेण न प्राप्नोति। कुतः न प्राप्नोति इत्युक्ते मामक इत्यत्र यः ककारः वर्तते अयं ककारः प्रत्ययस्थः नास्ति। यथा पूर्वमुक्तं शका इत्यत्र यः ककारः सः प्रत्ययस्थः नास्ति धातुस्थः इति। तद्रीत्या अत्रापि मामक इत्यत्र यः ककारः वर्तते अयं ककारः प्रकृतिस्थः नाम प्रातिपदिकस्थः भवति प्रत्ययस्थः नास्ति इति हेतोः सूत्रेण इत्थं न प्राप्तम्। अतः वार्तिकं तेन मामिका इत्यत्र अनेन वार्तिकेन इत्थं प्रवर्तते। एवमेव वार्तिके द्वितीयः अंशः वर्तते नरक। नरान् कायति नाम कायति इत्युक्ते कै शब्दे इति धातुः। नर इत्युपपदपूर्वकात् कै शब्दे इत्यस्मात् धातोः वस्तुतः आदौ आदेशोपदेशे अशिति इति सूत्रेण कै इत्यत्र ऐकारस्य स्थाने आत्वं विधीयते। नर का इति वर्तते। इदानीम् आदोर्पसर्गे कः इति सूत्रेण क प्रत्यये कृते नरका अ आतो लोप इडिते सूत्रेण का इत्यत्र आकारस्य लोपे सति नरक अ नरक टाप् प्रत्ययः नरक आ इति स्थिते अत्रापि टाप् परः वर्तते ककारः वर्तते ककारात् पूर्वमकार वर्तते सुपः परः अयं नास्ति सर्वाणि निमित्तानि सन्ति किन्तु अत्रापि अयं ककारः यः वर्तते धातुस्थः अयं ककारः न तु प्रत्ययस्थः इति सूत्रेण इति कारणेन सूत्रेण इत्थं न प्राप्तम्। अतः अनेन वार्तिकेन इत्थं विधीयते नरिका नरान् कायति या स्त्री नरिका नाम ये नराः पुरुषाः गच्छन्तः भवन्ति तान् सर्वानपि या स्त्री आह्वयति सा नरिका इत्यर्थः। सम्प्रति एतावत् किं जातं प्रत्ययस्थात्कात् पूर्वस्यदाप्यसुबैधसूत्रस्य वार्तिकं सम्पन्नम् अनन्तरं वार्तिकं तत्र स्वीकृतं वर्तते मामकतरयोरुपसङ्ख्यानमिति तस्यापि व्याख्यानं सम्पन्नं। सम्प्रति द्वितीयं वार्तिकं वर्तते त्यक् त्यपोश्च इति नाम त्यक् प्रत्ययान्ते त्यप् प्रत्ययान्ते च इत्थं भवति इति। उदाहरणं दक्षिणस्याम् अदूरे इत्यस्मिन् अर्थे दक्षिणादाच् इति सूत्रम् आच् प्रत्ययः भवति। तत्र चकारसर्वमन्दलोपे दक्षिणा आ दक्षिणा सवर्णदीर्घे ततः नाम दक्षिणस्याम् अदूरे इति अर्थे दक्षिणा इति शब्दः निष्पन्नः। भवार्थे दक्षिणा पश्चात् पुरसस्त्यक् इति सूत्रेण त्यक् प्रत्ययः भवति। त्यक् इत्यत्र ककारसर्वमन्दलोपः नाम दक्षिणा त्य किति च किति परे अचामादेरचः वृद्धिः स्यात् इति दक्षिण इत्यत्र दकारोत्तरवर्तीयः अकारः तस्य अकारस्य ऊर्ध्वौ आकारे दाक्षिणात्य अनन्तरं दाक्षिणात्य इति शब्दः स्त्रीत्वविवक्षायां टाप् प्रत्ययः क्रियते। दाक्षिणात्य टाप् अज्ञाते इति सूत्रेण कप् प्रत्यये कृते दाक्षिणात्यक टापि इदानीं नाम दाक्षिणात्यक टाप् इति वर्तते। अत्र वस्तुतः सूत्रेण इत्थं वक्तुं शक्येत किन्तु अत्र किं जातं का प्रत्ययः वर्तते अज्ञाते अर्थे प्रत्ययसम्बन्धी अयं ककार निमित्तानि सन्ति किन्तु प्रत्ययस्थात् सूत्रेण यदित्वं नित्यं प्राप्तं तन् बाधित्वा उदीचामातस्थाने यगपूर्वायाः इति वक्ष्यमाणेन सूत्रेण वैकल्पिके इत्वे प्राप्ते नित्यम् इत्वस्य सिद्ध्यर्थम् इदं वार्तिकम् आरब्धं नाम त्यक् प्रत्ययान्ते तु
उदीचामादस्थाने इति सूत्ररीत्या वैकल्पिकमित्वं न प्रवर्तते किन्तु नित्यमेव इति। एवं त्यप् प्रत्ययस्य त्यप् प इति इह भव इत्यस्मिन् अर्थे इह इति अव्ययं तस्मात् अव्ययात्यप् इति सूत्रेण त्यप् प्रत्ययः पकार संबन्धलोपे इह त्य ततः टाप् इहत्य आ अज्ञाते कः नाम इहत्या क केणः ह्रस्वः इहत्यक पुनः टाप् इहत्यक आ टापरः अस्ति। एवं तत्र ककारः वर्तते प्रत्ययसम्बन्धी किन्तु अत्रापि पूर्वोक्तया रीत्या सर्वेषु निमित्तेषु सत्सु प्रत्ययस्थादिसूत्रनित्वं वक्तुं शक्यते किन्तु उदीचामातस्थानिकपूर्वसूत्रेण वैकल्पिकमित्वं प्राप्तं तद्बाधनेन नित्यस्य इत्वस्य विधानार्थम् इदं वार्तिकम् आवश्यकं तेन इह तीका इति एकमेव रूपं भवति इत्वघटितं। सम्प्रति शेखररीत्या किञ्चित् सूत्रार्थं परिशीलयामः। कात् इत्यत्र वर्णमात्रग्रहणम् इति शेखरकाराः सम्प्रति विचारः कुत्र इत्युक्ते प्रत्ययस्थात् कात् पूर्वस्य इत्युक्तम् अत्र क इत्युक्ते अकारसहितः क इति स्वीक्रियते एव अकारस्य उच्चारणार्थं क इति हल् मात्रं स्वीक्रियते एव नाम अकारसहितः क इति स्वीक्रियते एव नो चेत् व्यञ्जनमात्रं हल् मात्रं स्वीक्रियते वा इत्यत्र विचारः। ककारादिति अनेन वर्णमात्रं विवक्षितं नाम उदाहरणेषु यत्र कुत्रापि क इत्यस्माद् वर्णात् परम् अवश्यं तत्र अकारः भवेदेव इति नास्ति नियमः। क इत्यस्ति चेत् तावता पर्याप्तम् अकारः उच्चारणार्थम् इति सूचयति न च कारिका इत्यत्र अकारेण व्यवधानात् आपरककाराभावेन इत्वा अनापत्तिः एकादेशेऽपि अचः परस्मिन् स्थानिवत्वात् व्यवधानमेव आपि परतः अकारस्य कात् पूर्वस्य इत्यर्थेऽपि निर्दिष्टपरिभाषोपस्थितेः व्यवहिते न प्राप्नोति इति वाच्यम् येन नाव्यवधानमिति न्यायेन अकारव्यवधानेऽपि प्रवृत्तेः इति शेखरकाराणां पङ्क्तयः। इदानीं क्रमशः एतासां पङ्क्तीनाम् अर्थं विचारयामः। ककारात् पूर्वस्य इति अर्थः वर्णितः। ककारात् सूत्रे कार इति नास्ति प्रत्ययस्थात् कात् पूर्वस्य किन्तु दीक्षितमहाशयैः अर्थवर्णनवेलायां ककारात् पूर्वस्य इत्युक्ते ककार इत्युक्ते वर्णात् कारः इति वार्तिकं तेन वार्तिकेन अकारः इकारः उकारः इतिवत् अत्रापि ककारः इत्युक्ते क इति वर्णात् कारप्रत्ययः भवति अतः अत्रापि क इति वर्णस्य नाम व्यञ्जनमात्रस्य ग्रहणं न तु अकारसहितस्य इति। इदानीं प्रश्नः कारक इति प्रातिपदिकात् टा प्रत्यये कृते कारिका इति भवद्भिः उदाहरणं दत्तं किन्तु कारक आ इति दशायाम् अकारस्य अनेन इत्वं कृतं कारिका इति किन्तु आपि परे अयं ककारः न भवत्येव कुतः इत्युक्ते अकारेण व्यवधानात्। जाग्रते पश्यन्तु भवद्भिः किमुक्तम् आपि परे यः ककारः इत्युक्ते अत्र ककारः नास्ति कारक ककारात् परम् अकारोऽप्यस्ति। इदानीम् आपि परे नाम अव्यवहितपूर्वः यः ककारः इति वक्तुं न शक्यते मध्ये अकारव्यवधानमस्ति अतः कथम् इत्थं प्रवर्तते इति प्रश्नः। उभयोः अकारयोः सवर्णदीर्घेऽपि कारक आ सवर्णदीर्घः क्रियताम् अचः परस्मिन् पूर्वविधौ परनिमित्तकः अजादेशः स्थानिवस्या स्थानिभूतः पूर्तेन दृष्टस्य कार्ये कर्तव्ये इति स्थानित्वम् अस्ति। यदा स्थानित्वं वर्तते अकारव्यवधानम् अस्ति एव यदा अकारव्यवधानं वर्तते तस्मिन् दृष्टे पूर्वस्य इति परिभाषानुसारेण अव्यवहितपूर्वस्य ककारस्य इत्वम् अत्र तु मध्ये अकारव्यवधानमस्ति कथमित्वम् एवञ्च अकारव्यवधानात् इत्वं न स्यादेव इति आक्षेपः प्रदर्शितः। अस्य आक्षेपस्य समाधानमुक्तं येन न व्यवधानं तेन व्यवहितेऽपि कार्याणि भवन्ति इति कश्चन न्यायः वैयाकरणानां। येन न अव्यवधानं तेन व्यवहितेऽपि कार्याणि भवन्ति इति कोऽसौ न्यायः
किमस्य स्वरूपम् इति सदृष्टान्तं वयं किञ्चित् विचारयामः। पुगन्तलघूपधस्य च इति सूत्रम्। अनेन सूत्रेण सार्वधातुके आर्धधातुके च प्रत्यये परे लघूपदगुणः उक्तः। यथा भेदकः, भिदुल विदारणे लकारस्य इत्संज्ञा भिदु, नुल् सूत्रे नुल् प्रत्ययः क्रियते। पूर्वोक्तरीत्या अनुबन्धलोपे युवोर्णक उ इत्यादेशे भिदु वु अकादेश भिदु अक। अयम् अक इति प्रत्ययः वर्तते आर्धधातुकं शेषः इति सूत्रानुसारेण आर्धादिसंज्ञकः भवति नुल् प्रत्ययः। तस्मिन् प्रत्यये परे इदानीं पुगन्तलघूपधस्य च लघूपधस्य इकारस्य गुणः कर्तव्यः, किन्तु सार्वधातुके आर्धधातुके च प्रत्यये परे लघूपधस्य इत्युक्ते अव्यवहितपूर्वस्य, किन्तु दकारः तत्र व्यवधानं भवति। दकारे यदा व्यवधानं भवति अव्यवहितपूर्वः इक् न भवति इति हेतोः अत्र गुणो न स्यात्, किन्तु भेदके रूपमिष्टम्। अतः न केवलमत्र लघूपदगणे यत्र तत्र सर्वत्रापि, तर्हि किं कर्तव्यं नाम यत्र कुत्रापि लघूपदं निमित्तीकृत्य यानि यानि कार्याणि उक्तानि तत्र सर्वत्रापि इयमेव स्थितिः। अतः अयं न्यायः स्वीकृतः। येन वर्णेन प्रकृते पश्यामः भेदो इत्यत्र दकाररूपेण वर्णेन न अव्यवधानम् इत्युक्ते व्यवधानं नास्तीति न, अव्यवधानम् इत्युक्ते व्यवधानं नास्तीति व्यवधानमेव भवति। तत्र वचनसामर्थ्यात् गुणः इति सिद्धान्तकौमुद्याम् इयं प्रक्रिया वर्तते, भूधातु प्रक्रियामेव। अत्र सत्यं नाम सार्वधातुके आर्धातुके च प्रत्यये परे कस्य गुणः उक्तः लघूपधस्य अङ्गस्य। लघूपधम् अङ्गं तत्र विद्यमानः इत्युक्ते अवश्यं किं नाम उपधा इति चेत् अलोन्त्यात् पूर्वपधः, अन्त्यादलः पूर्ववर्णोपधा संज्ञं स्यात्। पूर्वसिकः इत्युक्ते उपधा यत्र स्वीक्रियते अयं तु तत्र अवश्यं व्यवहितमेव भवति। अथापि वचनसामर्थ्यात् अत्र गुणः प्रवर्तते इति तत्र उक्तं। तद्वत् कारक आ इत्यत्रापि आपिपरे यः ककारः इत्युक्ते अवश्यं ककारोत्तरवर्ती अकारः व्यवधानतया अस्ति चेदपि येन नाव्यवधानं तेन व्यवहिते वचनसामर्थ्यात् इति अत्र इकारादेशः सिद्ध्यत्येवतः कारिक इति रूपसद्वो नास्ति किञ्चित् बाधकम्। अत्र नागेशोपाध्यायः रथकट्यादौ च नातिप्रसङ्गः नाम पूर्वमुक्तम्। अत्र क इति शब्देन हल्मात्रं व्यञ्जनमात्रं गृह्यते, अकारसहितः क इति वर्णः नास्ति इति वर्णग्रहणं भवति इत्युक्तम्। अत्र किं मानम् इति चेत् रथकट्यादौ च नातिप्रसङ्गः। क इति सङ्घातग्रहणे तु एतिका इत्याद्यसिद्धिः। अकचि अकारस्य उच्चारणार्थतया कशब्दाभावात् न यासयोः इति ज्ञापकेन वर्णग्रहणम् इत्येव ज्ञाप्यते। अगज्विधायकस्थम् अकारवैशिष्ट्यम् आदाय इत्तुप्रवृत्तिज्ञापकाश्रयणे तु गौरवं तावतापि प्रत्ययस्थत्वांश अनुपपत्तेश्च इति शेखरकाराणां पङ्क्तयः। अत्र इदानीम् एतासां पङ्क्तीनाम् अर्थः विवरीते। भवद्भिः उक्तं किल येन नाव्यवधानं तेन व्यवहिते वचनसामर्थ्यात् इत्येवं रीत्या कारिका इत्यत्र व्यवधानस्य सत्त्वेपि भवति इति। तर्हि रथकट्या इत्यत्र दोषः अस्ति। कथम् इति चेत् आदौ अर्धकट्या नाम किम् इति चेत् रथानां समूहः इत्यर्थे अर्धशब्दात् इनित्रकट्यचश्च इति तद्धितप्रकरणे सूत्रम्। तेन सूत्रेण समूहार्थे कट्यच् प्रत्ययः विधीयते। कट्यच् इत्यत्र चकारसर्वन्दलोपे कट्य रथकट्य ता प्रत्यये कृते अर्थकट्या इति। अत्र अमरकोशः त्रिषद्वैपादयोरथ्यार्धकट्यार्धौ रजे इति। रथ्या रथकट्या इति शब्दद्वयं रथानां समूहः इत्यस्मिन् अर्थे वर्तते इति। सम्प्रति यथा कारिका इत्यत्र वर्णव्यवधानेऽपि त्वं भवति इत्युक्तं, तर्हि
रथकट्या इत्यत्रापि आपरः वर्तते, कट्या इत्यत्र अत्रापि व्यवधानमस्ति, तर्हि नाम अनभीष्ट रथिकट्या इति भवतु इति चेत् न। कुतः इत्युक्ते तत्र इत्थं कथं सम्पादितं येन नाव्यवधानं तेन व्यवहितेव वचनसामर्थ्यादिति। अदम सूत्रस्य वैयर्थ्यभिया तत्र एकवर्णव्यवधाने सत्येव तत्तत् कार्याणि भवन्ति, बहुषु वर्णेषु व्यवहितेषु रथकट्ये इति किं जातं, टकारः यकारः अकार इत्येतावन्तः वर्णाः व्यवधानतया सन्ति इति हेतोः अत्र तु इत्थं न प्रवर्तते इति। एवं स्थिते पूर्वमुक्तं सूत्रे कात् इत्यत्र अकारः उच्चारणार्थः क इति हल्मात्रस्य ग्रहणम्, अत एव एतिका इति रूपं सिद्ध्यति। कथम् इत्युक्ते एतद् दकारान्तं प्रातिपदिकं, तत्र अव्ययस्वरनाम्नाम् अकच् पराक्टे इति सूत्रेण अकच् प्रत्ययो विधीयते। एतद् इत्यत्र अद् इति टि, ततः पूर्वं नाम एत् अदु इत्यनयोर्द्वयोर्मध्ये अक इति प्रविशति, नाम एत् अक अद् पररूपे एतकद् इति जातम्। अस्मात् सुप्रत्ययः त्यदादीनमः इति सूत्रेण दकारस्य स्थाने अकारादेशः, अधोगणसूत्रेण पररूपे कृते सति एतक, टा प्रत्ययः एतक आ इति। अत्र अकार विशिष्ट ककारस्य प्रत्ययस्तत्वाभावनम् अकच् इत्यत्र जाग्रते श्रूयताम्, अ क अ च इति चत्वारः वर्णाः। चकारस्य यथा इत्संज्ञा उक्ता, ककारोत्वर्तिनः अकारस्य वित्संज्ञा भवति अक्। इदानीं प्रत्ययस्थात् कात् पूर्वस्य इति सूत्रे अकार सहितस्य ककारस्य ग्रहणम् इत्युक्ते अत्र एतक इत्यत्र ककारः वर्तते, नास्ति शङ्का, किन्तु स तु अकार सहितः नास्ति। कुतः इत्युक्ते अकारः तत्र इत्संज्ञकः वर्तते, अतः प्रत्ययस्थत्व अभावात् इत्थं न स्यात्। अतः अस्मिन् सूत्रे अकारः उच्चारणार्थ एव। क इति व्यञ्जनमात्रस्य ग्रहणे प्रमाणं प्रदर्शयन्ति नागेशोपाध्यायः, न यासयोः इति सूत्रं प्रमाणम् इति। नाम अत्र प्रत्ययस्थात् सूत्र क इत्युक्ते व्यञ्जनमात्रस्य ग्रहणं, न तु अकारसहितस्य ककारस्य इत्यत्र न यासयोः इति सूत्रं ज्ञापकं भवति। कथम् इति चेत् न यासयोः यत् तदोः अस्य न इत्वम् इति सूत्रार्थः। नाम यच्छब्दसम्बन्धी यः अकारः तद् शब्दसम्बन्धी च यः अकारः तत्र इत्थं न भवति। नाम प्रत्ययस्थाद् इत्यादिना सूत्रेण प्राप्तस्य निषेधबोधकमिदं सूत्रम्। उदाहरणं यका सका, अत्र किञ्चित् प्रक्रिया द्रष्टव्या। यद् प्रातिपदिकं पूर्वोक्तरीत्या अव्ययस्वरणाच् सूत्रेण अकच् प्रत्ययः क्रियते, नाम यद् इत्यत्र दकारात् पूर्वम् अक्, नाम यक यद् य अक् अतोगण पररूपे कृते यक् अ, नाम यक् द यकद्। एवं तद् इत्यत्र तकद्। सुप्रत्ययः त्यदादीन सूत्रेण अत्वं भवति, गुणपररूपे यक, अनन्तरं सुप्रत्ययः टा प्रत्ययः यक आ। एवं तद् इत्यत्रापि एषैव प्रकारे अकच् प्रत्ययः क्रियते। विशेषक इत्युक्ते तदो स सावनन्त्योः इति सूत्रेण तत्र तकारस्य स्थाने सकारादेशः भवति सक आ। अत्र यदि अकारसहितस्य ककारस्यैव इत्थं भवति तर्हि अत्र पूर्वमुक्तं किल, अकच् इत्यत्र अन्त्यः यः ककारोत्तरवर्ति अकारः स तु इत्संज्ञकः लुप्तः। यदा लुप्तः अकारसहितः ककारः अत्र नास्ति इति हेतोः प्रत्ययस्थाद् इत्यादिसूत्रनित्वस्य प्राप्तिरेव नास्ति। प्राप्तेरेव अभावे अत्र निषेधार्थं क्रियमाणं न यासयोः इति सूत्रं व्यर्थं। तद्व्यर्थं सत् किं ज्ञापयति इत्युक्ते व्यञ्जनमात्रस्य ग्रहणं। व्यञ्जनमात्रम् इत्युक्ते अत्र क यकद् यक् सक् इति व्यञ्जनमात्रमस्ति इति हेतोः इत्थं प्राप्तं, तन्निषेधार्थं सूत्रं चरितार्थं भवति इति। एतावता न यासयोः इति सूत्रं किं सूचयति, किं ज्ञापयति इत्युक्ते अस्मिन् सूत्रे का इत्यनेन व्यञ्जनमात्रस्य ग्रहणं भवति इत्यत्र प्रमाणं भवति। न च वर्णग्रहणे एतिका इत्यादौ अकार व्यवधानात् इत्वा अप्राप्तिः
ద్వయోరకారయోః ఏకాదేశే తాపాసః ఏకాదేశస్య స్థానివద్భావాత్ ఏకేనైవ అకారేణ వ్యవధానాత్ పునః స్థానివత్వం తు న లక్ష్యే లక్షణస్య సకృదేవ ప్రవృత్తేః తాపాసః ఏకాదేశస్య స్థానివత్వం వక్తుం అశక్యం తస్య టావేకాదేశేన అపహారేణ అదర్శనాత్ అతయేవ నయాసయోరితి నిషేధ సార్థక్యం ఇది శేఖరకారాణం పంక్తయః. అత్ర ప్రశ్నః క ఇతి హల్మాత్రగ్రహణం ఇది పక్షే ఏతికా ఇత్యత్ర ఇత్వ అనాపత్తిః. పునరపి శంక కుతః అకచ్ ప్రత్యయః యదా క్రియతే ఏతకద్ త్యదాద్యత్వే సుప్రత్యయ కృతే అదోగణ సూత్రేణ పరరూపే కృతే ఏతక ఆ నామ అకార వ్యవధానం అత్ర వర్తతే. నామ ఏతక ఆ అత్ర కిం జాతం టా ప్రత్యయः परः अस्ति मध्ये अकारः वर्तते अकार व्यवधानं वर्तते हेतोः अत्र कथं चेत् समाधानं भोः द्वयोः अकारयोः पररूपं क्रियते. एतकद् दकारस्य स्थाने यः अकारः प्रवृत्तः तत्र पररूपं भवति. अनन्तरं सवर्णदीर्घस्य क्रियते. अचः परस्मिन् सूत्रेण तस्य स्थानिवत्वम् एतेन ఏకేన ఏవ అకారేణ వ్యవధానమస్తి ఇది హేతోః ఇత్థం నిరాబాధం. సత్యం భవద్భిః కిముచ్యతే ద్వయోః అకారయోః పరరూపం క్రియతే అనంతరం పునః సవర్ణదీర్ఘః క్రియతే అతః ఏక ఏవ అకారः ఇది. కింటు పరరూపస్య పునః స్థానివత్వం క్రియతే. భవద్భిः కిం కృతం సవర్ణదీర్ఘే కృతే సతి స్థానివత్వం స్వీకృతం అజః పరస్మిన్ సూత్రేణ नाम सवर्णदीर्घ संबद्धः. किन्तु पररूपे कृते सति तत्र यः एकादेशः जातः तस्य स्थाने उत्तम क्रियते. नाम अकारद्वय व्यवधानमस्ति एव इति चेत् भोः लक्ष्ये लक्षणं सकृदेव प्रवर्तते नासकृत् इति वर्तते. अतः अचः परस्मिन् सूत्रेण कस्य स्थानोद्भावः उक्तः अकस्सवर्णदीर्घे सूत्रिणः सवर्णदीर्घः कृतः तस्य स्थानोद्भावः उक्तः. पुनः द्वयोः अकारयोः पररूपे कृते स्थानिवत्वं न प्रवर्तते लक्ष्ये लक्षणं सकृदेव प्रवर्तते न असकृतो इति न्यायात्. अन्यथा प्रागुक्तरीत्या अकारद्वय व्यवधानेन प्राप्तेरेव अभावे निषेधासङ्गति स्पष्टैव इति पूर्वमुक्तम्. इदानीम् असुपः इति न अङ्गविशेषणम् इति विचारः. स्थग्रहणं तु स्पष्टार्थं प्रत्ययस्थात् इति स्थग्रहणस्य आवश्यकता नास्ति. प्रत्ययात् कात् पूर्वस्य इति वक्तुं शक्यते. केवल ककारस्य प्रत्ययस्य अभावात् असुप इति बहुव्रीहिणा न अंगविशेषणं बहुचर्मिका इत्यादौ इत्वा अनापत्तेः प्रत्ययलक्षणेन अंगस्य सुब्वत्वात् न लुमता इति तु नात्र लुमता लुप्ते प्रत्यये यदंगं तस्य कार्ये तन्निषेध प्रवृत्तेः इदं तु टापि अंगम् इति दिक्. नाम प्रत्ययात् कात् पूर्वस्य असुपः प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुप इत्येव स्थग्रहणं मास्तु इति चेत् सत्यं स्थग्रहणं केवलं स्पष्टार्थमेव. नाम प्रत्यये तिष्ठति इति प्रत्ययस्थः इत्युक्ते केवलं ककारः नाम व्यञ्जनमात्रं ककारः प्रत्ययत्वेन कुत्रापि नास्ति इति हेतोः. यदि अन्येपि वर्णाः सन्ति तदानीं प्रत्ययस्थः यः ककारः इति तत्र अन्ये वर्णाः केवलं क इति हल् मात्रं कुत्रापि न भवति. अनन्तरम् असुपः इत्यत्र न विद्यते सुपु यस्मिन् असुप् इति बहुव्रीहिण अङ्गविशेषणं नैव भवति. कुतः प्रत्ययलक्षणेन पुनः सुब्वत्वात् सुपः परो न चेदित्युक्तं. पुनः अत्र अङ्गविशेषणं भवति चेत् सुब्वत्वमेव वर्तते. नलुपताङ्गस्य इति निषेधः आयाति किल इत्युक्ते अंगकार्ये एव स निषेधः. सूत्रार्थः लुमता शब्दे लुप्ते तन्निमित्तम् अंगकार्यं न स्यात्. इदानीं बहुचर्मिका इत्यत्र टाप् निरूपित अंगस्य कार्यं वर्तते. सुब्निरूपितम् अंगमिदं नास्ति इति हेतोः नलुपताङ्गस्य निषेधः न प्रवर्तते. यदा निषेधो नास्ति प्रत्ययलक्षणं वर्तते तेन सुपः पर एव भवति इति हेतोः तत्र इत्थं न स्यात्. अतः असुप इति निषेधस्य आवश्यकता भवति. अनन्तरं सूत्रोदाहरण प्रत्युदाहरणं नाम शेखररीत्या अत्र को विशेषः नास्ति. पूर्वमुक्तमेव अत्र लघुव्याख्याने इदं सर्वमागतं. सर्विकेति अव्ययसर्वनाम्नाम् अकच् प्राक्टे इति सूत्रेण अकच् प्रत्ययः क्रियते. कारिकेति करोते ऋण्वल् नौ शब्दान् स्वार्थे कः
सुपः परो नेति प्रसज्य प्रतिषेधेन व्याख्याने फलमाह बहुपरिवराजका इति पर्युदासेः समुदायस्य सुभिन्नत्वेन सुबन्तभिन्नत्वेन च ततः परत्वात् इत्थं दुर्वारम् अतः अत्र अशुभः इत्युक्तम् अनन्तरं प्रसज्य प्रतिषेधस्य समाश्रितः परिवराजक इत्यत्र परिपूर्वात् वर्जैर्नुलि बहुव्रीहौ सुपः लुक्कि कुर्तेऽपि प्रत्ययलक्षणेन आपः सुबन्तात् परत्वं बोध्यं तेन तत्र परिवराजक इत्यत्र न इत्थं प्रवर्तते कटुके इति आपासः सवर्णदीर्घात् पूर्वं वारुणादाङ्गस्य बलीयस्त्वात् अपवादत्वाच्च अन्त्यककारादुकारस्य इत्थं न इत्थं स्यात् तद्वारणार्थम् इदं वक्तव्यम् इत्येवं रीत्या अत्र उदाहरणानां प्रत्युदाहरणानां च विषये नागेशोपाध्यायैः एवं रीत्या वाक्यानि तत्र प्रवृत्तानि सन्ति आशयः स्पष्ट एव वर्तते एवं स्थिते मामकदर्घ्यो उपसंख्यानम् अत्र विशेषः नास्ति मामके इति कस्य प्रत्ययस्थत्वा मामक इत्यत्र कस्य नाम ककारस्य प्रत्ययस्थत्व अभावात् सूत्रेण अप्राप्ते वचनं मम इयम् इति विग्रहे युष्मदस्मदोरनितरस्यां कैञ्च इति अणि तवकममकावेकवचने सूत्रेण ममकादेशे आदिवृद्धिः एतावत् मामिका इत्यत्र नरान् इति कै शब्दे इत्यस्य आदेशोपदेशसूत्रेण आत्वे आदोन्वसर्गे सूत्रेण कप्रत्यये आतुर्विसूत्रेण आलोपः तेन तत्र नरिका इत्येवं रीत्या रूपं सिद्ध्यति इति एतावत् एतत् सूत्रार्थविचारोऽपि सम्पन्नः एतावत् अस्मिन् पाठे प्रत्ययस्थात्कात् पूर्वस्यादाप्यसुभैतसूत्रस्य लघुव्याख्यानं मामकदर्घ्यो उपसंख्यानं त्यक्तपोश्चेति वार्तिकद्वयविचारः कात् इत्यत्र व्यञ्जनमात्रग्रहणे ज्ञापकत्वम् एतिक इत्यत्र इत्वा अनापत्तिरूपशङ्का तस्याः शङ्कायाः वारणम् अशुभ इति नाङ्गविशेषणम् इति शेखररीत्या उदाहरणप्रत्युदाहरणविचारः ततः मामकदर्घ्यो उपसंख्यानमिति वार्तिकस्यापि शेखररीत्या विचारः कृतः इत्येवमाद्याः अंशाः अस्मिन् पाठे विशदतया चर्चिताः इति शम्।